हरिः ओम् नमो नमः सर्वान् सर्वाः च प्रणमामि। साप्ताहिकः विषयः मृत्युर्मा अमृतं गमय। उपनिषद् मन्त्रः खलु, तस्य च इदम् अन्तिमं चरणं। सम्पूर्णः मन्त्रः एव अस्मान् सूचयति यत् असतो मा सद्गमय। हे भगवन्, यत् असत् वर्तते, सत्स्वरूपः परमात्मा, असत्स्वरूपं सर्वमपि यद् मायिकं, तस्मात् सत्स्वरूपं परमात्मानं प्रति अस्मान् गमय इति। असतो मा सद्गमय। कुत्रापि परमात्मानं विहाय मनः संस्थाप्यते चेत्, कुत्रापि सद्दृष्टिर्न भवति। जगदिदं, जगति तले विद्यमानाः पदार्थाः, शरीरं, वस्तूनि सर्वमपि अन्ततो गत्वा तु असत् एव प्रतिभाति। यतोहि सत्स्वरूपः, सत्यस्वरूपः परमात्मा एव। अत एव तु आदावेव मङ्गलाचरणे एव सच्चिदानन्दरूपाय विश्वोत्पत्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नमः। भगवान् एव सत्स्वरूपः। असतः सद्गमय। यतोहि असत्स्वरूपं प्रतिभाति चमत्कृतयुक्तम्, असत्स्वरूपम् अस्मान् सर्वान् मोहयति। विष्णोर्माया भगवति यया सम्मोहितं जगत्। किन्तु एतत् बहु चिन्तनीयम्, एतत् अस्माभिः चिन्त्यं। सत्स्वरूपं विहाय कुत्रापि सुखं नास्ति, यतोहि सुखस्वरूपः एव परमात्मा, यतोहि परमात्मनि एव सुखं। परमात्मनि यत् सुखं, तत् सुखम् एव सत्यसुखं, सत्सुखं, निरन्तरं सुखं। तस्यैव अनुभूतिः, तस्य सुखस्यैव अनुभूतिः परमात्मनः सत्स्वरूपज्ञानं विना परमात्मनि तल्लीनता न तावत् प्राप्तुं न शक्यते। अत्र प्रार्थना वर्तते, असतो मा सद्गमय, तमसो मा ज्योतिर्गमय। मां यद् अखण्डं, यद् परमात्मनः ज्योतिस्वरूपं, तं स्वरूपं प्रति मां नीत्वा गच्छ। अत्र तमसः इत्युक्ते अज्ञानम्, अज्ञानात् ज्ञानं प्रति नय। माम् अज्ञानात् ज्ञानं प्रति नय। यत्तमः, यदन्धकारः अज्ञानात्मकं, तस्मात् मम
ज्ञानं प्रति गमनं भवेत्। त्वं गमय इति, यतो हि यदि जीवनस्य लक्ष्यं यदि अमृतस्य प्राप्तिः तदा स्वाभाविकतया अस्माभिः यत् असतः त्यागं कृत्वा सद्ग्रहणं करणीयं भविष्यति। अज्ञानात्मकं यत् तमः तस्य त्यागं कृत्वा यत् परमात्मनः ज्ञानज्योतिः, अत एव तु प्रज्वालितो ज्ञानमयप्रदीपः। अतः ज्ञानदीपस्य अस्माभिः आधारः ग्रहीतव्यः भविष्यति। तदनन्तरं यदि जीवने सत् आश्रयः कृतः, असत्त्यागः कृतः, यदि जीवने अज्ञानान्धकारस्य त्यागः कृतः, यदि जीवने ज्ञानप्रकाशस्य आश्रयः कृतः, तदा एव मृत्योः मृत्युतः मानवस्य कल्याणं भवति, अमृतप्राप्तिः भवति। यतो हि ऋते ज्ञानान्न मुक्तिः। एतदमृतं किम्? एतदमृतं परमात्मनः ज्ञानं कृत्वा, परमात्मनः यत् शाश्वतं पदं, तत् शाश्वतं पदं वयं प्राप्नुमः। अतः मृत्योर्माम् अमृतं प्रति गमय। अत्र यथा क्रमं तस्य पात्रतायाः उत्कर्षः भवति। अमृतं प्रति तदा एव गन्तुं शक्नोति यदा मृत्युभयः गच्छति। मृत्योर्भयः तदा गच्छति यदा तेन सदसद्विवेकः प्राप्तः, यदा तेन ज्ञानं प्राप्तं, यदा तेन तमसः नाशः कृतः, यदा तेन सदा सर्वदा ज्योतिः अर्थात् भगवत्तत्त्वं भगवत्तत्त्वज्ञानं तस्य भगवत्तत्त्वज्ञानस्य अथवा ज्ञानरूपदीपः तस्य दीपस्य प्रकाशः प्राप्तः। तत् भगवद्दीपप्रकाशस्य प्राप्तिर्तदा भवति यदा भगवत्समीपे गच्छति। असतो मा सद्गमयो, असतः त्यागं कृत्वा सत्प्रतिमां नय इति मया अत्र सरलार्थः यथावसरं प्रतिपादितः। पुनश्च यथावसरं एनमेव विषयम् अवलम्ब्य सप्ताहं यावद्वयं व्याख्यास्यामः। अस्तु, नमो नमः, प्रणमामि च, शुभरात्रिः।